अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। साम्प्रतं प्रमुखवार्ताः। राज्येषु केन्द्रशासितप्रदेशे च निर्वाचनप्रचाराभियानं प्रबलतया जायमानम्। केरलं राज्ये प्रधानमन्त्रिणं मोदिनं समेत्य भाजपादलस्य अनेके वरिष्ठनेतारः कुर्युः प्रचारम्। कांग्रेस दलस्य नेतुः राहुल गान्धेः अपि अल्पुझा जनपदे जनसभा नियता। अन्यैः अपि दलैः प्रचारे प्रयुज्यते समस्तशक्तिः। पश्चिम बंगाल राज्ये मतदातॄन् तर्जनाय टीएमसी दलस्य नेता राजू मंडलः मुर्शिदाबादे निगडितः। मालदा हिंसा प्रकरणस्य मुख्यः आरोपी मोफ्केरुल इस्लाम इत्यसौ 14 दिवसानाम् आरक्षि निग्रहणे प्रेषितः। ईरान देशेन संयुक्तराज्य अमेरिका देशस्य 48 होरावधिकस्य युद्धविरामस्य प्रस्तावः अस्वीकृतः। तावत् ईरान देशेन संयुक्तराज्य अमेरिका देशस्य वायुविमानद्वयं ध्वस्तम्, अथ एकः तस्य सञ्चालकः अपि लुप्तः। अफगानिस्तान देशे चिरं रात्रौ 5.8 तीव्रतापरः भूकम्पः। काबुल नगरे 8 जनानां मृत्युः। पाकिस्तान भारतयोः अपि अनुभूतं गतं भूकम्पनम्। आईपीएल इत्येतस्यां प्रतियोगितायां स्वप्राङ्गणे अपि चेन्नई सुपर किंग्स इत्येतत् दलं पंजाब किंग्स दलेन 5 स्तोभैः पराभूतम्। तावत् अद्य स्पर्धाद्वयं भवेत्। तत्र मुम्बई दलं सम्मुखीकुर्यात् दिल्ली कैपिटल्स दलम्। अपरतः द्वितीये दले राजस्थान दलं सम्मुखीकुर्यात् गुजरात टाइटन्स इत्येतत् दलम्। साम्प्रतं वार्ताः विस्तरेण। केरल राज्ये विधानसभा निर्वाचनानि आलक्ष्य प्रचारः तीव्रः जायमानः अस्ति। अत्र क्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यस्य तिरुवल्ला स्थले राष्ट्रिय जनतान्त्रिक संयुतेः जनसभां सम्बोधयेत्। ततः परम् असौ तिरुवनन्तपुरं स्थले मार्गीयं प्रचारमपि कुर्यात्। सहैव प्रधानमन्त्री नरेन्द्र मोदी तिरुवनन्तपुरं जनपदस्य विभिन्न निर्वाचनक्षेत्राणां निजदल समर्थकैः प्रत्याशिभिः समम् अपि मेलनं कुर्यात्। तत्रैव भाजपादलस्य अनेके वरिष्ठाः नेतारः अद्य केरलं राज्ये निर्वाचनप्रचारे स्युः। भाजपादलस्य नेत्री वित्तमन्त्रिपदासीना निर्मला सीतारमणः अद्य पेरुम्बवूर् इत्यत्र जेबी पथियक्कल इत्येतस्य समर्थने मार्गीयप्रदर्शनं कुर्यात्। ततः परं सायं 6 वादने मनालूर विधानसभा क्षेत्रे मनापड़ी इत्यतः पवारत्ती इति यावत् अधिवक्तुः के अनीश कुमार इत्येतस्य समर्थने अपि सम्मिलिता स्यात्। तत्रैव भाजपादलस्य नेता जगत प्रकाश नड्डाः नय्याट्टिनकारा इत्यत्र टीबी जंक्शन इत्यतः टाउन इति यावत् एस राजशेखरन मायर इत्येतस्य समर्थने मार्गीय प्रदर्शनं कुर्यात्। तत्रैव भाजपादलस्य नेता किरण रिजिजू इत्येषः चेलक्कारा इत्येतस्य रॉयल पैलेस सभागारे के बालकृष्णन इत्येतस्य समर्थने आयोजितायां जनसभायां प्रतिभागितां कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी एप्रिल मासस्य 23 दिनाङ्के नियतं विधानसभा निर्वाचनम् आलक्ष्य पुदुच्चेरी केन्द्रशासितप्रदेशे भव्यं मार्गीय प्रदर्शनं कृतवान्। प्रधानमन्त्रिणं द्रष्टुं मार्गेषु महान् जनसम्मर्दः अभवत्। जनैः प्रधानमन्त्रिणः पुष्पवर्षाभिः स्वागतं कृतं। जनसमूहानि भारतमातुः विजयः भवतु, मोदी मोदी इति उद्घोषान् कुर्वन्ति स्म। प्रधानमन्त्रिणा तेभ्यः सर्वेभ्यः हस्तप्रसारपुरस्सरम् अभिवादनं पुरस्कृतवान्, अथ तेषां स्नेहाभिव्यक्तये आभारं प्रकटितवान्। प्रधानमन्त्री मोदी तत्र स्वदलस्य समर्थकान् सम्मिल्य तेषां निर्वाचनपरम् उत्साहम् अतोऽपि संवर्धितवान्।
तत्रैव निर्वाचनप्रचाराय कांग्रेस दलस्य नेतुः राहुल गान्धेः अपि अलपुझा जनपदे जनसभा नियता अस्ति। अथापि असौ कटप्पना कुन्नाथुनाड् इत्यनयोः स्थानयोः निर्वाचनप्रचारे कार्यक्रमे सम्मिलितः स्यात्। एतस्मिन् क्रमे निर्वाचनप्रचारे अन्यैः अपि दलैः समस्तशक्तिः प्रयुज्यते। तत्र तावत् केरलं राज्ये LDF इत्येतत् दलम् अपि निर्वाचनप्रचारे समस्तशक्त्या संरतम् अस्ति। माकपा दलस्य महासचिवः MA बेबी इत्यसौ अद्य कोट्टयम् इत्यत्र प्रचारं कुर्यात्। LDF इत्येतेन दलेन निर्वाचने पिनराई विजयन् इत्येतस्य नेतृत्वे स्वासने परिष्कारस्य लक्ष्यं स्थापितमस्ति। तत्रैव तमिलनाडु विधानसभा निर्वाचनानि आलक्ष्य भाजपा इत्येतेन दलेन सर्वेभ्यः अपि 27 आसनेभ्यः प्रत्याशिनां नामानि घोषितानि सन्ति। अत्र क्रमे केन्द्रीय मन्त्री L मुरुगन् 79 आसनाय प्रत्याशित्वेन घोषितः अस्ति। तत्रैव पूर्वराज्यपालः तमिलसाई सौन्दर्यराजन् इत्येषः मायलापुर विधानसभासनात् निर्वाचनं स्पर्धिष्यते। एतस्मिन् क्रमे वनथी श्रीनिवासन, कीर्तिका शिवकुमारः, कविता श्रीकान्तः, विजयधारिणी M राजू सिंह महिन्द्राः, C एलुमलाई, नैनार नागेन्द्रन इत्येषः MR गान्धी अपि भाजपा दलपक्षतः निर्वाचनानि स्पर्धिष्यन्ते। तत्रैव कर्णाटकराज्यस्य दावणगेरे स्थले एप्रिल मासस्य 9 दिनाङ्के आयोजयिष्यमाणात् उपनिर्वाचनात् प्राक् राजनीतिकगतिविधयः तीव्राः जायमानाः सन्ति। अत्र क्रमे भाजपा कांग्रेस इति दलद्वयेनापि तत्र स्थले निर्वाचनप्रचारः समाचर्यते। तावत् दलद्वयेन अपि परस्परम् आरोपारोपपुरस्सरं राज्ये कृतानि अनुचितकार्याणि वर्णितानि। अथ भविष्ये जनहितं निध्याय कार्याचरणाय मतदातारः समाश्वासिताः। तावत् भाजपा इत्येतस्य दलस्य नेतारः आसनद्वये अपि जयपरं समाश्वासनं प्रकाशितवन्तः। राष्ट्रपतिपदासीना द्रौपदी मुर्मु जनजातीय खेल प्रतिभा विषये एकं लेखं प्रकाशितवती। अथ जनजातीय क्षेत्रेषु बालानां प्राकृतिक खेल प्रतिभाम् अथ परम्परां देशस्य महदुपलब्धित्वेन कथितवती। असौ उक्तवती यत् खेलो इंडिया इत्येतेन अभियानमाध्यमेन जनजातीय युवानः विशेषतः बालिकाः प्रशिक्षणावसरं प्राप्नुवन्ति। अत्रान्तरे राष्ट्रपतिना जनजातीय खेल प्रतिभाः देशस्य अमूल्य सामाजिक पूंजीत्वेन प्रतिपादिता। अथ असौ कथितवती यत् ग्रामीण वनाञ्चल क्षेत्रेषु बालेषु प्राकृतिकरूपेण खेलकौशल विकासः भवति। एषा एव प्रतिभा भविष्ये देशाय गौरवं संधत्ते। अत्रान्तरे राष्ट्रपतिवर्या ओडिशा राज्यस्य जाजपुरस्य अंजलिमुण्डायाः उदाहरणं प्रकाशितवती। स्वीये सन्देशे राष्ट्रपतिवर्या विश्वासं प्रकाशितवती यत् जनजातीय यूनाम् एषा प्रतिभा वैश्विक खेल महाशक्तित्वेन भारतस्य निर्माणे महत्वपूर्णां भूमिकां निभालयिष्यति। खेलो इंडिया खूब खेलो इंडिया इत्येतेन सन्देशेन समम् असौ यूनः उन्नतिपथम् आश्रयितुं प्रेरितवती। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः अद्य बिहारराज्य प्रवासं कुर्यात्। अत्रान्तरे उपराष्ट्रपतिः मोतिहारी स्थितस्य महात्मा गान्धी केन्द्रीय विश्वविद्यालयस्य तृतीये दीक्षान्त समारोहे मुख्यातिथित्वेन सहभागितां समाचरेत्। सहैव असौ पश्चिमचम्पारण स्थले स्थितं भितिहर्वा गान्धी आश्रमम् अपि गच्छेत्। राजधान्यां नवदिल्ल्याम् अयोध्या पर्व इत्येतन्नाम्ना आस्था संस्कृति समन्वितः कार्यक्रमः आयोज्यमानः अस्ति। इंदिरा गांधी राष्ट्रीय कलाकेन्द्रे एप्रिल मासस्य 3 दिनाङ्कतः 5 दिनाङ्कं यावत् आयोज्यमाने एतस्मिन् कार्यक्रमे अयोध्यायाः सांस्कृतिकाध्यात्मिक ऐतिहासिकरिक्थस्य उत्कृष्टं दर्शनं जायमानमस्ति। तद्यथा रामराज्यं शबरी के राम इति सन्निभेषु विषयेषु चर्चा, सांस्कृतिक प्रस्तुतयः, लोककलाः च कार्यक्रमस्य विशेषाकर्षणभूताः सन्ति। कार्यक्रमस्य उद्घाटनसत्रे अनेके प्रमुखाः गणमान्याः सहभागितां कृतवन्तः। अथ अयोध्या विषये वर्तमान भविष्यगतान् निजविचारान् उपस्थापितवन्तः। अत्रान्तरे इंदिरा गांधी राष्ट्रीय कलाकेन्द्रस्य अध्यक्षः राम बहादुर रायः अयोध्यानगरं भारतीय सांस्कृतिक चेतनायाः प्रतीकत्वेन प्रतिपादितवान्। भविष्य की अयोध्या कैसी होगी, भविष्य की अयोध्या के बारे में
वहाँ के लोगों की सहभागिता होनी चाहिए, वहाँ के संत महात्माओं की सहभागिता होनी चाहिए और उन लोगों की भी सहभागिता होनी चाहिए जिनके मन में भविष्य की अयोध्या की एक स्पष्ट रूपरेखा है। तत्रैव राजस्थानस्य उपमुख्यमन्त्रिपदासीना दिया कुमारी कथितवती यत् अयोध्यानगरं भारतीयपरम्परायाः मर्यादायाः च आदर्शरूपं स्थलम् अस्ति। अयोध्या पर्व हमारे लिए विशेष महत्व रखता है, जो कि भारत की सांस्कृतिक चेतना और पुनर्जागरण का प्रतीक बन गया है। अयोध्या केवल एक वाक्य नहीं बल्कि एक दर्शन है। अयोध्या केवल एक स्थान नहीं बल्कि एक विचार और आदर्श है। कार्यक्रमे जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा इत्येषः स्वीये संबोधने कथितवान् यत् अयोध्यायाः विकासः भारतस्य सांस्कृतिक पुनर्जागरण दिशि महत्वपूर्ण पदक्रमत्वेन अस्ति। अयोध्या हमें याद दिला रही है कि प्रगति का अर्थ अपनी जड़ों को भूलना नहीं होता। अयोध्या हमें याद दिला रही है कि हमें जीवन में सिर्फ गति नहीं प्राप्त करनी है बल्कि दिशा भी सही रखनी है। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ प्रत्यादेशं विहितवान् यत् संयुक्त राज्य अमेरिका देशस्य सेनया अधुना यावत् ईरान देशे यत् अवशिष्टं तस्य विनाशः न आरब्धः अस्ति। तेन उक्तं यत् अधुना तस्य अग्रिमलक्ष्यत्वेन ईरान देशस्य सेतूर्जाधारभूतसंरचनाः स्युः। तेन उक्तं यत् ईरान देशस्य नवीनशासनस्य नेतृत्वं जानाति यत् किं विधेयम् अथ एतत् शीघ्रमेव विधेयम्। एतद् वक्तव्यं तेन तेहरान इत्येतद् वाशिंग्टन इत्येतेन समं सन्धिं विधानाय आह्वानत्वेन उक्तं यद्धि युद्धविरामम् अपि नयेत् इति। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावलीति कार्यक्रमः अद्य सायं 7:30 डीडी न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः 7:00 द्रष्टुं शक्नुवन्ति। पश्यन्तु कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलच्चित्रम् अस्मान् च अधुना आज्ञापयन्तु। कृत्य साहसम् चरैवेति जब तक चरण वही मधु विंदती। जब आदमी बढ़ता है इस क्रम में तो उसे लक्ष्य अपना प्राप्त होता है।